अथ द्वितीयोऽध्यायः वैशम्पायन उवाच उषित्वा खाण्डवप्रस्थे सुखवासं जनार्दनः पार्थैः प्रीतिसमायुक्तैः पूजनार्होऽभिपूजितः गमनाय मतिं चक्रे पितृर्दर्शनलालसः धर्मराजम् अथामन्त्र्य पृथाञ्च पृथुलोचनः ववन्दे चरणौ मूर्ध्ना जगद्वन्द्यः पितृष्वसुः सतया मूर्ध्न्युपाघ्रातः परिष्वक्तश्च केशवः तदर्शानन्तरं कृष्णो भगिनीं स्वां महायशाः तामुपेत्य ऋषिकेश प्रीत्या बाष्पसमन्वितः अर्थ्यं तथ्यं हितं वाक्यं लघुयुक्तमनुत्तमम् उवाच भगवान् भद्रां सुभद्रां भद्रभाषिणीं तया स्वजनगामिनी श्रावितो वचनानि सः सम्पूजितश्चाप्य सकृच्छ्रिश असा चाभिवादितः तामनुज्ञाप्य वार्ष्णेयः प्रतिनन्द्य च भामिनीं ददर्शानन्तरं कृष्णां धौम्यं चापि जनार्दनः ववन्दे च यथा न्यायन् धौम्यं पुरुषसत्तमः द्रौपदीं सान्त्वयित्वा च आमन्त्र्य च जनार्दनः भ्रात्नभ्यगमद्धीमान् पार्थेन सहितो बली भ्रातृभिः पञ्चभिः कृष्णो ऋतश्चक्र इवामरैः अर्चयामास देवांश्च द्विजांश्च यदुपुङ्गवः माल्यजप्य नमस्कारैर्गन्धैरुच्चावचैरपि सकृत्वा सर्वकार्याणि प्रतस्थेतस्थुषां वरः स्वस्ति वाच्यार्हतो विप्रान् दधिपात्रफलाक्षतैः वसुप्रदाय च ततः प्रदक्षिणमवर्तत काञ्चन्नं रथमास्थाय तार्क्षकेतनमाशुगं गदाचक्रासिशारङ्गद् यैरायुद्धैश्च समन्वितम् तिथावथ च नक्षत्रे मुहूर्ते च गुणान्विते प्रययौ पुण्डरीकाक्षम् सैन्यसुग्रीववाहनः अन्वारुरोह चाप्येनम् प्रेम्णा राजा युधिष्ठिरः अपास्य चास्य यत्तारम् तारुकं यन्त्रुसत्तमम् अभीषुन् सम्प्रजग्राह स्वयं कुरुपतिस्तदा उपारुह्यार्जुनश्चापि चामरव्यजनंसितम् रुक्मदण्डं बृहन्मूर्ध्नि दुधावाभिप्रदक्षिणम् तथैव भीमसेनोऽपि यमाभ्यां सहितो वशी पृष्ठतोऽनुययौ कृष्णम् ऋत्विक्पौरजनैर्वृतः स तथा भ्रातृभिः सार्धम् केशवः परवीरः अनुगम्यमानः शुशुभे शिष्येरिव गुरुः प्रियैः पार्थमामन्त्र्य गोविन्दः परिष्वज्य
च पीडितं युधिष्ठिरं पूजयित्वा भीमसेनं यमौ तथा परिष्वक्तो भृशन्ताभ्यां यमाभ्याम् अभिवादितः ततस्तैः संविदं कृत्वा यथावन्मधुसूदनः निवर्तयित्वा च तदा पाण्डवान् सपदानुगान् त्वां पुरीं प्रययौ कृष्ण पुरन्दर इवापराः लोचनैरनुजग्मुस्ते तमादृष्टिपथात् तदा मनोभिरनुजग्मुस्ते कृष्णं प्रीतिसमन्वयात् अतृप्तमनसामेव तेषां केशवदर्शने क्षिप्रमन्तर्दधे शौरिश्चक्षुषां प्रियदर्शनः अकामा इव पार्थास्ते गोविन्दगतमानसाः निवृत्त्योपयसु युः सर्वे स्वपुरं पुरुषर्षभाः स्यन्दनेनाथ कृष्णोऽपि समये द्वारकामगात् इति श्रीमहाभारते सभापर्वणि द्वितीयोऽध्यायः।